ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिगवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः वसवः सान्ध्या हस्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनशम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुग्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय
स्वप्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नासायत्येष वैभूतं तथैव सृजति प्रभुः व्यायत्येष तपत्येष वर्ष्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचित् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य धृतोऽभवत् अधरविवदनिरीक्षा रामं मुदितमानः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पातिगवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः वसवः सान्ध्या हस्विनौ मारुतो मनुः
वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुग्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासाय त्येष वैभूतं तथैव सृजति प्रभुः व्यायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् विराचम्य शुचित् भूत्वा
धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य धृतोऽभवत् अधरविवदनिरीक्षा रामं मुदितमानः परमं प्रहृष्यमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिगवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः वसवः सान्ध्या हस्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुग्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः
उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे। नासायत्येष वैभूतं तथैव सृजति प्रभुः। व्यायत्येष तपत्येष वर्षत्येष गभस्तिभिः। येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः। येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च। कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा। पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्या तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान्। त्रिराचम्य शुचित् भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमः। सर्वयत्नेन महतावधे तस्य धृतोऽभवत्। अधरविवदनिरीक्षा रामं मुदितमानः परमं प्रहृष्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं। दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यमक्षयं परमं शुभम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं
देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिगवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः वसवः सान्ध्या हस्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुग्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासाय त्येष वैभूतं तथैव सृजति प्रभुः व्यायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्
त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्या शुचित् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महतावधे तस्य धृतोऽभवत् अधरविवदनिरीक्षा रामं मुदितमानः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरे